नमस्कारः मित्राणि, आगच्छन्तु अद्य संस्कृतवर्णमालाभ्यासं कुर्मः। संस्कृतवर्णमालायाम् 48 अक्षराणि सन्ति। तासु अ, आ, इ, ई, उ, ऊ, ऋ, ऋ, लृ, ए, ऐ, ओ, औ इति 13 स्वराः सन्ति। तेषु अ, इ, उ, ऋ, लृ एते ह्रस्वस्वराः सन्ति। तथा आ, ई, उ, ऋ, ए, ऐ, ओ, औ एते दीर्घस्वराः सन्ति। अम् अनुस्वारः, अः विसर्गः। अग्रे व्यञ्जनानि। संस्कृते 33 व्यञ्जनानि सन्ति। ते द्विविधानि, वर्गीयव्यञ्जनानि, अवर्गीयव्यञ्जनानि इति। वर्गीयव्यञ्जनानां मध्ये 5 वर्गाः सन्ति। कवर्गस्य क, ख, ग, घ, ङ। चवर्गस्य च, छ, ज, झ, ञ। टवर्गस्य ट, ठ, ड, ढ, ण। तवर्गस्य त, थ, द, ध, न। पवर्गस्य प, फ, ब, भ, म। आहत्य 25 वर्गीयव्यञ्जनानि सन्ति। तेषु क, ख, च, छ, ट, ठ, त, थ, प, फ एतानि कर्कषव्यञ्जनानि इति। तथा ग, घ, ज, झ, ड, ढ, द, ध, ब, भ एतानि मृदुव्यञ्जनानि। प्रतिवर्गस्य पञ्चमाक्षरम् इत्युक्ते कवर्गस्य ङ, चवर्गस्य ञ, टवर्गस्य ण, तवर्गस्य न, पवर्गस्य म एते अनुनासिकाः इति। अवर्गीयव्यञ्जनानि य, र, ल, व, श, ष, स, ह इति 8 अवर्गीयव्यञ्जनानि सन्ति। वर्गीयव्यञ्जनानां क, ग, ङ, च, ज, ञ, ट, ड, ण, त, द, न, प, ब, म तथा अवर्गीयव्यञ्जनानां य, र, ल, व एतानि अल्पप्राणाक्षराणि सन्ति। वर्गीयव्यञ्जनानां ख, घ, छ, झ, ठ, ढ, थ, ध, फ, भ तथा अवर्गीयव्यञ्जनानां श, ष, स, ह एतानि महाप्राणाक्षराणि सन्ति। अवर्गीयव्यञ्जनानां य, र, ल, व एतान् अन्तस्थवर्णाः इत्यपि वदन्ति। तथा च अवर्गीयव्यञ्जनानां श, ष, स, ह एतान् ऊष्मवर्णाः इत्यपि कथयन्ति। अग्रे पुनः संस्कृताभ्यासं कुर्मः। तावत्पर्यन्तं नमस्कारः, पुनर्मिलामः।